योगः अर्जुन उवाच एवं सततयुक्ताये भक्ताः स्वां परिभासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो एव नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। एकक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च ऊर्ध्वस्तमचलं ध्रुवं संयमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूताहिते रताः। देशोऽधिकतरस्तेषाम् अव्यक्ता सप्तचेतसम् अव्यक्ता हि दुःखं देहवतीरवाप्यते ते सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन